सर्वेषां नमस्कारः। वयं गत सप्ताहे इत्युक्ते गतवर्गे वयं श्लोकत्रयं पठितवन्तः। तत्र अन्ये केचनापि सन्ति अद्य वर्गे इति कारणेन सामान्यतया किम् इति वदामि, श्लोकान् पुनः न पठामः। तत्र आहत्य किम् उक्तम् इति दृष्ट्वा वयम् अग्रे गच्छामः। अत्र षोडशः अध्याये भगवान् वदति, तत्र प्रथम श्लोके एव सः अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थिति दानं तमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। तत्र निर्भयता, हृदयशुद्धिः, स्थिरता इत्युक्ते कुत्र ज्ञाननिष्ठायां स्थिरता, दानं, दमः, यज्ञः, स्वाध्यायः, तपः, आर्जवः, वक्रता नास्ति इति एकः स्वभावः। एतादृशं सात्विक बुद्धि भवति चेत् शुद्धव्यवहारः इत्यर्थः। तत्र किं किं भवति इत्येव श्लोकत्रये भवति। द्वितीयश्लोके अहिंसा सत्यमक्रोधस्त्यागशान्तिरपैशुनं दयाभूतेषलोलुप्तं मार्दवं ह्रीरचापलम्। इत्युक्ते अहिंसा, तत्र सत्यं, क्रोधराहित्यं, त्यागः, शान्तिः, अनन्तरम् अन्येषां दूषणं वयं न वदामः, तादृश परदूषणप्रवृत्ति नास्ति, तादृशस्वभावः, दया, अनन्तरं निस्सङ्गता, मृदुत्वम्, अनन्तरं चापल्यं नास्ति इति ह्रीरचापलम्। तद् बहुविध गुणानुक्तवन्तः। तृतीयश्लोके तेजक्षमा धृतिशौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत इति तत्रापि बहुविध गुणानां विषये दैविक स्वभावः भवति चेत् किं किं भवति इति सम्पूर्णतया विवरणं कृतवन्तः। अनन्तरमेव चतुर्थश्लोकतः आरभ्य आसुरी सम्पत् किम् इति वदति। दैवी सम्पत् किम् इति एव श्लोकत्रये भगवता वर्णितमस्ति। तस्य विवरणं ये नूतनजनाः सन्ति, श्रोतुम् इच्छति, गतवर्गस्य अपलोड करोमि एतद् यूट्यूब मध्ये, तदानीं भवन्तः पश्यन्तु। विश्वसंस्कृतम् इति यूट्यूब चैनल मध्ये भवति। एतत् श्लोकम् अपलोड न कृतवन्तः, श्लोकत्रयं, तद् इदानीं करोमि, तदानीं भवन्तः तद् श्रोतुं शक्नुवन्ति। सविस्तरं शाङ्करभाष्यसहितं वयं गतवर्गे तस्मिन् विषये चिन्तनं कृतवन्तः। इदानीम् अत्र अग्रे विवरणं करोति, आसुरी सम्पत् किम् इति वदति। तदेव शाङ्करभाष्ये प्रथमतया वदति, अथ इदानीम् आसुरी सम्पत् उच्यते इति शाङ्करभाष्यम् अस्ति। तत्र श्लोकः कः इति प्रथमं पठामः, अनन्तरं तस्य शाङ्करभाष्यविषये, विवरणविषये, पदच्छेदविषये सर्वं पश्यामः। दम्भो दर्पोऽतिमानश्च क्रोधः पारुष्यमेव च
അജ്ഞാനം ചാഭിജാതസ്യ പാർത്ഥഃ സമ്പദമാസുരീം. പുനഃ അപി ശ്ലോകം പഠാമः. ദംഭോ ദർപ്പോഭിമാനശ്ച ക്രോധഃ പാരുഷ്യമേവ ച അജ്ഞാനം ചാഭിജാതസ്യ പാർത്ഥഃ സമ്പദമാസുരീം. സർവേ മിളിത്വാ ശ്ലോകം പഠാമः. സർവേ മ്യൂട്ട് मध्ये एव सन्ति, तदापि भवन्तः अपि पठन्तु. दम्भो दर्पोऽतिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थः सम्पदमासुरीम्. अत्र तस्य पदच्छेदः कः इति पश्यामः. दम्भः, दर्पः, अभिमानः च क्रोधः पारुष्यम् एव च. दम्भो दर्पोऽभिमानश्च, तत्र अभिमान इति प्रश्लेषः अस्ति. तत्र दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च. अनन्तरं क्रोधः पारुष्यम् एव च. द्वितीया पंक्तिः. अज्ञानं चाभिजातस्य, अज्ञानं च अभिजातस्य पार्थ एव संपदमासुरीं संपदमासुरीं. इदानीं पदानि दृष्टवन्तः. दम्भः, दर्पः, अभिमानः च क्रोधः पारुष्यम् एव च अज्ञानं च अभिजातस्य पार्थ संपदम् आसुरीम्. एतानि पदानि. दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थः सम्पदमासुरीम्. अनन्तरं तस्य पदार्थः द्रष्टव्यः. दम्भः एव तस्य विवरणं शाङ्करभाष्य सन्दर्भे वयं पश्यामः. दर्पः एव दम्भः इति एकः स्वभावः, दर्पः इति स्वभावः. अनन्तरम् अभिमानः च. अभिमानः इत्युक्ते अत्र दुरभिमानः इत्यर्थः. तदपि शाङ्करभाष्ये किञ्चित् विस्तृतरूपेण दत्तमस्ति. क्रोधः सामान्य अर्थः अत्र दृष्ट्वा विवरणं वयं तत्र पश्यामः. पारुष्यं परुष स्वभावः, कठोर स्वभावः इत्यर्थः. मृदुत्वं नास्ति इत्यर्थः. तत्र यदा दैवी सम्पत् विषये यदा उक्तवन्तः तदानीं तत्र एतस्य विपरीत स्वभावः उक्तः. पारुष्यम् इत्यस्य विपरीत स्वभावः तत्र उक्तः. एवं च एतत् सर्वं दम्भः, दर्पः, अनन्तरम् अभिमानः. अभिमान इत्युक्ते किम् इति अत्र अस्माभिः विवरणं द्रष्टव्यं, तदा एव स्पष्टता भवति. क्रोधः, अनन्तरं पारुष्यं कठोरता, एतत् सर्वम्. अनन्तरम्
अज्ञानं च अज्ञानमेव अज्ञानम् इत्युक्ते अभिजातस्य एवम् उत्पन्नस्य अभिजातस्य इत्युक्ते एवम् उत्पन्नस्य पुरुषस्य हे पार्थ हे अर्जुन सम्पदम् आसुरीम् एतत् सर्वमेव आसुरी सम्पत् इति उक्तवन्तः किं किम् आसुरी सम्पत् इति उक्तमत्र अर्थं विवरणे पश्यामः तथापि अत्र आसुरी सम्पत् किं किम् इति उक्तमस्ति दम्भः दर्पः अभिमानः क्रोधः पारुष्यम् अनन्तरम् अज्ञानम् एतत् सर्वमेव कस्य स्वभावः हे पार्थ पारुष्यम् एतावत् अज्ञानपर्यन्तम् एव आसुरी सम्पत् यस्य अस्ति तस्य स्वभावः इति तस्य पदार्थः अनन्तरम् अन्वयः पार्थ दम्भः दर्पः च अभिमानः च क्रोधः पारुष्यं च अज्ञानम् एव आसुरीं सम्पदम् अभिजातस्य सामान्यतया अन्वयः पार्थमाहूय वदति दम्भः दर्पः च अथवा अभिमानः च सर्वं मिलित्वा दम्भः दर्पः अभिमानः च अथवा क्रोधः पारुष्यम् अज्ञानम् एतत् सर्वम् एव आसुरीं सम्पदम् अभिजातस्य अन्वयः पार्थ दम्भः दर्पः च अभिमानः च क्रोधः पारुष्यं च अज्ञानम् एव आसुरीं सम्पदम् अभिजातस्य सामान्यः अर्थः कः हे पार्थ ये च आसुरीं गुणयुक्ताः भवन्ति आसुरीक गुण दैवी गुण आसुरी गुणः इति द्वयम् उक्तवन्तः एवं भवति इति देवी सम्पद् देवी गुणाः सन्ति चेत् तेषां स्वभावानां विषये प्रथम श्लोकत्रये विवरणं कृतवन्तः अनन्तरम् आसुरी सम्पत् किम् इति वदति तत्र किं किम् उक्तवन्तः हे पार्थ ये च आसुरीं गुणयुक्ताः सन्ति तादृशाः भवन्ति ते दम्भः दर्पः अभिमानः क्रोधः पारुष्यम् अज्ञानम् इत्यादि गुणयुक्ताः भवन्ति इति सामान्यतया आसुरी सम्पत् विषये अपि उक्तम् श्लोकः कः दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् सामान्य अर्थः कः हे पार्थ ये च आसुरीं गुणयुक्ताः ये आसुरी गुणयुक्ताः सन्ति तेषां स्वभावाः के दम्भः दर्पः अभिमानः क्रोधः पारुष्यम् अज्ञानम् इत्यादि गुणयुक्ताः भवन्ति के आसुरी सम्पत् युक्ताः इति उक्त्वा अनन्तरं वयं तस्य एकैकस्य विवरणं शाङ्करभाष्ये कथम् उक्तम् अस्ति इति वदामः शाङ्करभाष्यम् अस्ति तत् प्रथमं पठामि तत्र दम्भो धर्मद्वजित्वम् दम्भः इत्युक्ते धर्मद्वजित्वम् इति उक्तमस्ति किम् इति पश्यामः दर्पः विद्याधन
स्वजनादि निमित्त उत्सेकः अतिमानः इत्युक्ते अतिमानः इति पूर्वम् एतस्मिन् विषये उक्तवन्तः तदेव शाङ्करभाष्ये वदति पूर्वोक्तः एव क्रोधः च पारुष्यम् एव च परुषवचनं यथा कथं वदति इत्युक्ते चक्षुष्मान् विरूपं रूपान् हीनाभिजनम् उत्तमाभिजनः इत्यादि तस्य अर्थः कः इति वदामि। एतावत् शाङ्करभाष्ये किं दम्भो धर्मद्वजित्वम् इति वदति। दम्भः इत्युक्ते धर्मद्वजित्वम् इत्येव वदति। इत्युक्ते धर्माचरणेषु आर्भाडप्रकटनं तदेव धर्मद्वजित्वम् इति वदति। तदेव दम्भः इति शाङ्करभाष्ये अर्थः दत्तः अस्ति। दम्भः इत्युक्ते धर्मविषयेषु धर्माचरणे अपि केचन किं कुर्वन्ति आर्भाडप्रकटनं कुर्वन्ति। धर्माचरणमेव करोति तदापि तत्रापि स्वस्य आर्भाडप्रकटनं ये कुर्वन्ति तदेव दम्भः इति वदति। कुत्र वदति एतत्? शाङ्करभाष्ये स्पष्टतया एतत् उक्तमस्ति। दम्भः इत्युक्ते किं? धर्माचरणेषु आर्भाडप्रकटनमेव धर्मद्वजित्वम्। तत्र किम् उक्तमस्ति? दम्भः इत्युक्ते धर्मद्वजित्वम्। धर्मद्वजित्वम् इत्युक्ते कः अर्थः? तत् शाङ्करभाष्ये नास्ति। कः अर्थः धर्मद्वजित्वम् इत्युक्ते? कः अर्थः इत्युक्ते धर्माचरणेषु आर्भाडप्रकटनम्। धर्मकार्येषु धर्मकार्यं करोति किन्तु तत्र स्वस्य स्वस्य नाम तत् सर्वं प्रकटनीयम् इति विचिन्त्य तत्र एतत् सर्वं प्रकटयति। तदेव धर्मद्वजित्वम् इति वदति। अनन्तरं दम्भः इत्युक्ते सः एव अर्थः। धर्मविषयेषु धर्मविषयान् सः करोति किन्तु तत्र स्वस्य प्रकटनं करोति तदेव दम्भः। दर्पः इत्युक्ते कः अर्थः? अन्य कुत्रचित् आर्भाडत्वं प्रकटयति। कुत्र कुत्र इति वदति, पश्यामः। तत्र वदति विद्या धन स्वजनादि निमित्त उत्सेकः इत्युक्ते कः अर्थः? विद्या इत्युक्ते ज्ञानं। तत्र ज्ञानमस्ति, विद्वत्त्वं यत्र अस्ति तत्र। अनन्तरं धनम् इत्युक्ते धनशेषी, धनिकः अस्ति तत्र स्वजनश्रेष्ठता। तत्र सर्वत्रापि किञ्चित् गर्वप्रकटनमेव दर्प इति वदति। दम्भः इत्युक्ते कः? दर्पः इत्युक्ते कः? तत् भिन्नं भिन्नं तत्र वदति। दम्भः इत्युक्ते धर्माचरणेषु आर्भाडप्रकटनं। दर्पः इत्युक्ते स्वस्य ज्ञानम् अस्ति इति अथवा धनम् अस्ति इति तादृशविषयेषु दर्पप्रकटनम् एव। तत्र अहङ्कारस्य प्रकटनम् एव दर्पः इति वदति। अनन्तरम् अतिमानः, तदपि वयं सामान्यतया तस्य अर्थम् अवगन्तुं शक्नुमः। यत् नास्ति
तद् अस्ति इति एक प्रकटनम् एव अतिमानः इति वदति। क्रोधः, क्रोधम् इत्युक्ते वयं जानीमः सामान्यतया अस्माकं स्वभावः एव क्रोधस्वभावः। अनावश्यकतया कोपप्रकटनं तदेव क्रोधः इति वदति। एतत् सर्वं शाङ्करभाष्ये एवमेव वदति। तृतीय अध्यायस्य द्वितीयश्लोकविवरणसन्दर्भे उक्तमस्ति इति शाङ्करभाष्ये भगवता उक्तं। पश्यतु, तत्र द्रष्टुं शक्यते। दम्भो धर्मद्वजित्वं, दर्पः विद्याधन स्वजनादि निमित्त उत्सेकः, अतिमानः इत्युक्ते पूर्वोक्तः। पूर्वोक्तः इत्युक्ते कुत्र पूर्वम् उक्तमस्ति इति तत्र न उक्तं। कुत्र इत्युक्ते तृतीय अध्यायस्य द्वितीयश्लोकस्य विवरणे शाङ्करभाष्ये एतस्य अर्थः उक्तः। अतिमानः इत्युक्ते अहं यद् नास्मि तत् सर्वम् अस्मि इति चिन्तयामि, तदेव तत्र उक्तमस्ति। तदेव अत्र पूर्वोक्तः इत्युक्ते सः एव अर्थः। क्रोधः च, क्रोधविषये अपि तस्मिन् श्लोके उक्तमस्ति इति वयम् अवगच्छामः। अतिमानः इत्युक्ते यद् नास्ति तद् अस्ति इति सः स्वयं चिन्तयति। अनन्तरं क्रोधः, सामान्यतया वयम् अस्माकं कोपस्वभावः, तदेव क्रोधः इति तत्र विवरणं कृतमस्ति। एवच पारुष्यम् इत्युक्ते परुषवचनम्। अनावश्यक इत्युक्ते अन्यान् कथं वयं निन्दनं कुर्मः, तद् परुषवचनानाम् उपयोगः। कथं तद् चक्षुष्मान् विरूपं रूपवान् इत्युक्ते यस्य किं वदामि, यः अन्धः अस्ति तं कथम् आह्वयामः? ओ नेत्र भवान् सर्वं पश्यन् अस्ति इत्यादि परुषं, तस्य परिहासः एव किल। यस्य चक्षुः नास्ति तम् उद्दिश्य वदामः किं भवान् सर्वं पश्यन् अस्ति इति परिहासरूपेण यदा वदामः तदेव पारुष्यम्। अथवा भिन्नभिन्नरीत्या विरूपमेकं किं वदामि, तस्य सौन्दर्यमेव नास्ति, तन् ओ बहु सुन्दरः अस्ति भवान् इति वद, तदेव विरूपं रूपवान्। अनन्तरं तादृश हीनः एकः अस्ति इति चिन्तयतु। हीनः तं किं वदामः? ओ भवान् उन्नतकुले जातः अस्ति इति इत्यादि वचनानि, तदेव उत्तमाभिजनः इति तं वदामः। हीनाभिजनम् उत्तमाभिजनः। हीन तद् किं वदामि, तत्र जन्म प्राप्तवान्, तं भवान् उन्नतकुलजातः इति तं परिहासरूपेण तं यदा वदामः तादृशम् इत्यादि। तत्र पश्यतु, तस्य कस्य पारुष्यम् इत्यस्य एव परुषवचनं। तद् किम् इति, यथा चक्षुष्मान् इत्युक्ते कं चक्षुष्मान् इति वदति अत्र, यस्य नेत्रं नास्ति तं तादृशरीत्या वदामः। विरूपम् ओ रूपवान् इति वदामः। हीनाभिजनम् उत्तमाभिजनः इति वदामः। सामान्यः तस्य अर्थः कः? परुषवचनानि इति तस्य अर्थः कः इत्युक्ते, यस्य नेत्रमेव नास्ति तमो भवान् सर्वमपि पश्यन् अस्ति इति परिहासरूपेण तं वदामः। अथवा विरूपः एकः अस्ति चेत् तं बहु सुन्दरः इति तम् उद्दिश्य वदति। अथवा हीन कुत्रापि स्थाने जन्म प्राप्तवान् तं किं वदामः, तम् उद्दिश्य वदति उत्तमकुलजातः
तादृश भिन्न अर्थे तादृश प्रयोगं करोति इत्यर्थः। तादृशमेव एकैकपदस्य अर्थः दत्तः। दम्भः इत्युक्ते किम् उक्तमस्ति तत्र? धर्मद्वजित्वम् इत्युक्ते धार्मिककार्येषु यः तस्य अहङ्कारं प्रकटयति इत्युक्ते धार्मिकविषयेषु इदानीं चिन्तयतु, कुत्रापि मन्दिरनिर्माणार्थं धनं दत्त्वा तत्र गत्वा स्वस्य नाम सर्वं सुवर्णलिप्या लिखित्वा स्थापनीयम् इति वदति। तादृशमस्ति किल? दम्भः इत्युक्ते तदेव। तद् कस्य स्वभावः इति? आसुरी स्वभावमेव। वास्तविकतया धार्मिककार्येषु अथवा दानं कुर्मः चेत् अस्माभिः कथं भवितव्यम् इति वदति? तस्मिन् विषये अनन्तरं प्रकटनं न करणीयं किल? तदेव दक्षिणहस्तेन वयं दद्मः चेत् वामहस्तपर्यन्तमपि तद् वामहस्तस्य ज्ञानं न भवेत्। तादृशदानमेव किं भवति इति वदति? तद् दैवी सम्पत् भवति तादृशदानं करोति चेत्। किन्तु दानं करोति चेदपि तद् आसुरी सम्पत् इति भवितुम् अर्हता अस्ति कदाचित्। कदा तद् इति वदति? तदेव शाङ्करभाष्ये सम्यक् विवरणं करोति। धर्मध्वजित्वम् इत्येव तस्य दत्तमस्ति दम्भः इत्युक्ते। धर्मध्वजित्वम् इत्युक्ते किम् इति उक्तं? किम् इति धर्मध्वजित्वम् इत्युक्ते? धार्मिककार्येषु आर्भाटप्रकटनमेव धर्मध्वजित्वम् इति वदति तत्र भाष्ये। अनन्तरं दम्भः उक्तः। दर्पः इत्युक्ते किम् इति उक्तं? विद्या अस्माकं ज्ञानमस्ति अथवा धनमस्ति अस्माकं, तत्र आर्भाटप्रकटनमेव दर्पः इति वदति। दम्भः इत्युक्ते भिन्नमस्ति, दर्पः सूक्ष्मार्थे एव। दर्पः इत्युक्ते भिन्नमस्ति। तत्र दर्पः इत्युक्ते विद्वान् अस्ति सः अथवा धनी अस्ति सः, धनिकः, धनी इत्युक्ते धनिकः अस्ति सः इति चिन्तयतु। तत्र सर्वत्र यदा तत्र सर्वत्र स्वजनश्रेष्ठता तस्य प्रकटनमेव दर्पस्वभावः इति वदति। गर्वः इति मलयाळभाषायां पदमपि अस्ति, अथवा अन्यत्रापि गर्वः इति वदन्ति किल? गर्वस्वभावः, तस्य एव अन्यनाम अस्ति दर्पः इति अपि। दम्भो दर्प। अनन्तरं किं किम् अस्ति? आसुरी स्वभावविषये वदति। एतत् सर्वं न भवितव्यं, तदर्थमेव एतत् पठामः। दम्भः न भवेत्, दर्पः, एतत् सर्वम् आसुरी स्वभावः एव। अतिमानः, अतिमानश्च इत्युक्ते यत्र नास्ति तद् अहमस्मि इति चिन्तयामः, तदेव अतिमानः इति वदति। तत्र एतस्य श्लोकस्य शाङ्करभाष्ये 3 अध्याये 2 श्लोकं पश्यतु इति उक्तमस्ति। तत्र किम् उक्तमस्ति इत्युक्ते अतिमानः इत्युक्ते यद् नास्ति तद् अस्ति इति चिन्तयामः। यत् स्थानं मम, यत्र यस्य स्थानस्य मम अर्हता नास्ति तद् मम अस्ति इति चिन्तयामः, तदेव अतिमानः इति वदति। अनन्तरं क्रोधः, क्रोधस्वभावः एव क्रोधः इति वदति। सर्वत्र किम् आवश्यकम्? अस्माकं क्षमाशीलः आवश्यकः, किन्तु क्षमा एव नास्ति। यत्किमपि शृणोति चेत् तत् पूर्वमेव तस्य प्रतिकरणं करोति, तदेव क्रोधस्वभावः इति तत्र विवरणं कृतमस्ति। अनन्तरं पारुष्यं, तदत्रैव विवरणं कृतमस्ति। पारुष्यम् इति पदस्य किम् उक्तमस्ति? परुषवचनम् इत्युक्ते यस्य यत् नास्ति इत्युक्ते, उदाहरणरूपेण शाङ्करभाष्ये यद् दत्तमस्ति, चक्षुः नास्ति, द्रष्टुं न शक्नोति, तम् भवान् सर्वं पश्यन् अस्ति, चक्षुष्मान् इति तस्य परिहासं करोति तद्। अनन्तरं विरूपी अस्ति एकः, तस्य रूपसौष्ठवं नास्ति, तम् उद्दिश्य बहु सुन्दरः इति वदति। तदेव तादृशं हीन स्थाने कुत्रापि उत्पन्नः, जन्म प्राप्तवान्, तम् उद्दिश्य
वदति भवान् उन्नतकुले जातः इति तम् उद्दिश्य वदामः एतादृश परुषवचनानि उपयुज्य यत् नास्ति तद् अस्ति इति उक्त्वा परिहासं यदा करोति परिहासरूपेण यदा वदामः तस्य नाम पारुष्यम् इति उक्तमस्ति तत्र विद्यमान सर्वपदानि वयं दृष्टवन्तः दम्भः दर्पः अतिमानः क्रोधः पारुष्यम् एव च अज्ञानं चाभिजातस्य पार्थः सम्पदमासुरीम् अज्ञानम् इत्यस्य शाङ्करभाष्ये किं वदति अज्ञानं च अविवेकज्ञानं कर्तव्याकर्तव्यादि कर्तव्यम् अकर्तव्यम् अस्ति किल कर्तव्याकर्तव्यादि विषयं मिथ्या प्रत्ययः अभिजातस्य पार्थ किम् अभिजातस्य इति आह सम्पदम् आसुरीम् असुराणां सम्पद् आसुरी ताम् अभिजातस्य इत्यर्थः अज्ञानम् इति द्वयमपि पदमस्ति किल तत्र तदपि वदति पदद्वयमपि पुनः वदति अज्ञानम् इत्युक्ते अग्रिमशाङ्करभाष्ये एव तद् उक्तमस्ति तत्र किम् उक्तम् अज्ञानम् इत्युक्ते किं विवेकराहित्यम् इति वदति अज्ञानं च अविवेकज्ञानम् इत्युक्ते अविवेकी अस्ति सः विवेकं किम् इति न जानाति तदा विवेकराहित्यं विवेकपरं नास्ति तस्य ज्ञानम् अस्ति इति सः स्वयं चिन्तयति किन्तु विवेकसहितं नास्ति तदेव अज्ञानं च तदज्ञानम् इति अविवेकज्ञानम् इति दत्तम् अविवेकज्ञानम् इत्युक्ते किं विवेकं विना यद् ज्ञानमस्ति तदेव अविवेकज्ञानं तदेव अज्ञानम् इति पदस्य अर्थः अनन्तरं कर्तव्याकर्तव्याद्विषय मिथ्याप्रत्ययः तद् किम् अस्ति अज्ञानं चाभिजातस्य अज्ञानस्य पुनः अपि विवरणं करोति कर्तव्य अकर्तव्य एतत् किं करणीयं किं न करणीयम् एतद् विषये सम्यक् ज्ञानं नास्ति तत्र मिथ्याबोधः इति वदति मिथ्याबोधः इत्युक्ते तद् किम् आवश्यकं तद् नास्ति अनावश्यकज्ञानं तत्र तदेव अभिजातस्य पार्थ किम् अभिजातस्य इति आह एतत् सर्वमेव सम्पदम् आसुरीम् असुराणां सम्पद् आसुरी ताम् अभिजातस्य इत्यर्थः आसुरी सम्पद् अभिजातस्य अभिजातस्य इत्युक्ते तत्र किम् इति तत्र उक्तं कर्तव्याकर्तव्यता बोधः नास्ति सः एव तादृशानां जनानां किं भवति इति वदति आसुरी सम्पत् युक्तजनाः ते इति वदन्ति आसुरी सम्पत् सहितं सः जन्म प्राप्तवान् इति वदति तत्र विद्यमान सर्वपदानां विवरणमेव शाङ्करभाष्ये दत्तं दम्भः दर्पः अतिमानः अनन्तरं क्रोधः पारुष्यं तावदुक्तम् अनन्तरं वदति अज्ञानं च भवति कस्य अभिजातस्य अभिजातस्य इत्युक्ते कर्तव्यता कर्तव्यम् इत्युक्ते यत् करणीयं यद् न करणीयं तत्र बोधः नास्ति सः कस्य अभिजातस्य पार्थ तादृशम् आसुरी सम्पत् सः यः जन्म प्राप्तवान् सम्पदमासुरीं तद् एव तत्र शाङ्करभाष्ये विवरणं कृतमस्ति एतस्य श्लोकस्य प्रत्येकं पदं स्वीकृत्य तत्र विवरणं कृतं दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च
അജ്ഞാനം ചാഭിജാതസ്യ പാർത്ഥഃ സമ്പദമാസുരീം തത്ര ദംഭോ ധർമ്മധ്വജിത്വം ദർപ്പഃ വിദ്യാധന സ്വജനാദി നിമിത്ത ഉത്സേകഃ അതിമാനഃ തത് പൂർവോക്തഃ ഇതി ഉക്തം. പൂർവോക്തഃ ഇത്യുക്തെ അധികം യത് നാസ്തി തത് അസ്മീതി ചിന്തയതി തദേവ പൂർവശ്ലോകെ ഉക്തം. തദേവ അത്ര പൂർവോക്തഃ ഇതി ഉക്തം. ക്രോധഃ ച പാരുഷ്യം ഏവ ച പരുഷവചനം യഥാ ഇത്യുക്തെ ചക്ഷുഷ്മാൻ വിരൂപം രൂപവാൻ ഹീനാഭിജനം ഉത്തമാഭിജനഃ ഇത്യാദി താവദേവ ശാങ്കരഭാഷ്ये अस्ति तस्य अर्थः एव मया उक्तः. अनन्तरं अज्ञानं च अविवेकज्ञानम्. अज्ञानम् इत्युक्ते अविवेकज्ञानं कर्तव्याकर्तव्यादि विषयमिथ्या प्रत्ययः. कर्तव्यं किम् अकर्तव्यं किम् इति अज्ञानं तदेव अज्ञानी. अभिजातस्य पार्थ किम् अभिजातस्य इति आह सम्पदम् आसुरीम् एतादृशमेव आसुरी सम्पत् सहित जन्मयः प्राप्तवान् तस्य स्वभावः असुराणां सम्पत् आसुरी ताम् अभिजातस्य इत्यर्थः. असुरप्रकृत्या यः जन्म प्राप्तवान् एतत् सर्वं तस्य स्वभावः इति अत्र विवरणं कृतमस्ति. आसुरी सम्पत् किम् इति तत्र यद्यदुक्तं तदेव वयं दृष्टवन्तः. शाङ्करभाष्ये यद् दृष्टवन्तः तदेव वयम् इदानीं विवरणसहितं दृष्टवन्तः. अनन्तरं वयम् अग्रिमश्लोकं पश्यामः. दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवी मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. मिलित्वा पठामः चेत् श्लोकम् एकवारं सर्वे वयं पठामः. दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. पुनः अपि एकवारं पठन्तु. दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. तस्य पदच्छेदः कः? दैवी सम्पत् सम्पद्विमोक्षाय इति अस्ति किल. सम्पत् विमोक्षाय निबन्धायासुरी इति अस्ति. निबन्धाय आसुरी मता मा शुचः सम्पदं दैवीमभिजातोऽसि दैवीम् अभिजातः असि पाण्डव. पदानि पश्यतु. दैवी सम्पत् विमोक्षाय निबन्धाय आसुरी मता मा शुचः सम्पदं दैवीम् अभिजातः असि पाण्डव. एतानि
തത്ര വിദ്യമാനാനി പദാനി സന്തി. തത്ര തസ്യ പദാർത്ഥഃ ദ്രഷ്ടവ്യഃ. പദാർത്ഥഃ അത്ര ദൈവീ ഇത്യുക്തെ ഈശ്വരീയ സമ്പദ് ഇത്യർത്ഥः കില. അപ്പൊ ഈശ്വരീയം ദൈവീ ഇത്യുക്തെ സമ്പദ് ഇത്യുക്തെ തത് സമ്പദ് ഇത്യേവ തസ്യ താദൃശ യത് അസ്തി തദേവ ദൈവീ സമ്പദ് ഇതി വദതി. വിമോക്ഷായ ഏതത് സർവം കിമർത്ഥം ഭവതി ഇതി വദതി. കിമർത്ഥം ശ്ലോകത്രയേ പ്രഥമ ശ്ലോകത്രയേ ദൈവീ സമ്പദ് കിം ഇതി ഉക്തം. അനന്തര ശ്ലോകേ ഏക ശ്ലോകേ ആസുരി സമ്പദ് കിം ഇതി വിവരണം കൃതം. തത് കിം കിം ഇത്യപി സമ്പൂർണതയാ ശാങ്കരഭാഷ്യസഹിതം വയം ദൃഷ്ടവന്തഃ. ദൈവീ സമ്പദ് കിം ആസുരി സമ്പദ് കിം ഇതി. തത് കിമർത്ഥം ഉക്തം ഇതി ഇദാനീം വദതി. കിമർത്ഥം തസ്യ വിഷയെ ഇദാനീം വിവരണം കരോതി ഇതി അത്ര സൂചയതി. കിം സൂചയതി അത്ര? ദൈവീ സമ്പദ് ഇത്യുക്തെ കിം ഇതി വദതി. ആസുരി സമ്പദ് കിം ഇതി ഉക്തവന്തഃ. തദേവ അത്ര പദാനാം അർത്ഥേഷു കിം വദതി? ദൈവീ ഇത്യുക്തെ ഈശ്വരീയം. ഈശ്വരീയം കിം കിം അസ്തി? ഈശ്വരീയം സമ്പദ് കിം കിം അസ്തി ഇതി വദതി. തത് കിമർത്ഥം ഇതി വദതി? വിമോക്ഷായ. തത് വിമോക്ഷായ ഇത്യുക്തെ മുക്തി നിമിത്തം. മുക്തയേ ഇതി അസ്തി. മുക്ത്यै. നിബന്ധായ. നിബന്ധായ ഇത്യുക്തെ ബന്ധനാർത്ഥമേവ ഭവതി. കിം ബന്ധനാർത്ഥം ഭവതി? ആസുരി. ആസുരി സമ്പദ് ബന്ധനാർത്ഥം ഭവതി. ദൈവീ സമ്പദ് സ്വതന്ത്രതാ നിമിത്തം ഭവതി ഇതി വദതി. മത ഏവമേവ. മാ ഇത്യുക്തെ മമ അഭിപ്രായഃ. മാ മത മമ അഭിപ്രായഃ. കസ്യ അഭിപ്രായഃ? ഭഗവതഃ അഭിപ്രായഃ. ശുചഃ ഇത്യുക്തെ ശോകഃ. ശോകം ഇത്യർത്ഥഃ. സമ്പദം ദൈവീം അഭിജാതഃ ഏവം ഉത്പന്നഃ. അസി ഇത്യുക്തെ പാണ്ഡവ. ഹേ പാണ്ഡവ, ഹേ അർജുന, ഏതത് സർവം കിമർത്ഥം ഇതി അത്ര പദാനാം അർത്ഥഃ പ്രഥമം പശ്യാമः. വിവരണം വയം അഗ്രേ ദ്രഷ്ടും ശക്നുമः. ദൈവീ ഇത്യുക്തെ ഈശ്വരീയം. ഈശ്വരീയ സമ്പദ് കിം ഇതി വദതി. സമ്പദ് സമ്പദേവ. വിമോക്ഷായ ഇത്യുക്തെ മുക്തയേ. മുക്തി നിമിത്തം. മോക്ഷായ സ്വാതന്ത്ര്യാർത്ഥം ഇത്യാദി അർത്ഥഃ. നിബന്ധായ. നിബന്ധായ ഇത്യുക്തെ ബന്ധനാർത്ഥം. കിം കിം ബന്ധനാർത്ഥം കാരണം ഭവതി? ആസുരി സമ്പദ്. ആസുരി ഇത്യുക്തെ ദൈവികം നാസ്തി, ഈശ്വരീയം നാസ്തി, ആസുരീയം. തത് കിം ഇതി മതം ഇത്യുക്തെ അഭിപ്രായ. മത ഇത്യുക്തെ മതം. മതം ഇത്യുക്തെ അഭിപ്രായഃ. മാ ഇത്യുക്ത ഭഗവതഃ അഭിപ്രായഃ. ശുചഃ ഇത്യുക്തെ ശോകം, ദുഃഖം. സമ്പദം ദൈവീം സമ്പദം. അനന്തരം അഭിജാതഃ ഏവം ഉത്പന്നഃ അസി പാണ്ഡവ അർജുന ഇത്യാദി പദാനാം അർത്ഥഃ. താത്പര്യ സമയെ സമ്പൂർണം മിളിത്വ ദ്രഷ്ടും ശക്നുമः. അന്വയഃ കഥം ഭവതി? ദൈവീ സമ്പദ് വിമോക്ഷായ ആസുരീ നിബന്ധായ മതാ പാണ്ഡവ മാ ശുച ദൈവീം സമ്പദം അഭിജാതഃ അസി ഇതി തസ്യ അന്വയഃ. തത്ര ദൈവഗുണയുക്താഃ മോക്ഷമാർഗേ അഗ്രേ ഗച്ഛന്തി. അസുരഗുണയുക്താഃ സംസാരചക്രേ ഏവ അനുവർത്തന്തെ. ശോകം മാ കുരു അർജുന, ഭവാൻ ദൈവഗുണയുക്തഃ ഇത്യേവ തസ്യ അർത്ഥഃ. ഇത്യുക്തെ പശ്യതു, ദൈവീ സമ്പദ് വിമോക്ഷായ തത്ര കിം വദതി? ദൈവഗുണയുക്താഃ മോക്ഷമാർഗേ അഗ്രേ ഗച്ഛന്തി. ഇപ്പൊ
दैवी सम्पद्विमोक्षाय इत्युक्ते दैविक सम्पत् ईश्वरीय सम्पत् इति यद् वदति तदेव प्रथम श्लोकत्रये उक्तमस्ति। तत्र गत्वा वयं द्रष्टुं शक्नुमः किं किं दैवी सम्पत् इति। तत् सर्वं किमर्थमस्ति? मोक्षार्थमस्ति। निबध्नायासुरीमता आसुरी सम्पत् किमर्थमस्ति? तद् द्वितीय इदानीं श्लोके वयं किं किम् उक्तवन्तः, किं किं दृष्टवन्तः, तद् सम्पूर्णम् आसुरी सम्पत् अस्ति इति वदति। आसुरी सम्पत् किमर्थमस्ति? तत् सर्वमपि आसुरी सम्पत् सर्वमपि दैवगुणयुक्तं दैवी सम्पत् विमोक्षाय निबध्नायासुरीमत आसुरी सम्पत् सर्वं किमर्थं भवति? बन्धनार्थं भवति। दैवी सम्पत् मोक्षार्थं भवति, आसुरी सम्पत् बन्धनार्थं भवति। एवम् एव मम अभिप्रायः इति। शोकं शुच मा शुच शोकं न करोतु। सम्पदं दैवीम् अभिजातोऽसि इत्युक्ते कः अर्थः? भवान् कथं हे पाण्डव भवान् कथं जन्म प्राप्तवान्? हे पाण्डव भवान् दैवी सम्पत् सहितमेव जन्म प्राप्तवान् अस्ति इत्येव मम अभिप्रायः। एतद् द्वयमपि वदति चेत् तस्य दुःखं भवति किल। कस्य दुःखं भवति? अर्जुनस्य। अर्जुनः चिन्तयन् भवति इदानीं मम आसुरी सम्पदेव अस्ति वा अथवा दैवी सम्पत् अस्ति वा इति न जानामि। तस्मात् भगवान् तत्र स्पष्टं करोति, मा शुच सम्पदं दैवीम् अभिजातोऽसि पाण्डव। अभिजातोऽसि पाण्डव, हे पाण्डव भवान् अवगच्छतु। भवान् किम् अवगच्छतु? भवान् शोकं न करोतु। कारणं मम अभिप्रायः भवान् दैवी गुणसम्पत् युक्तः अस्ति इत्येव। एतद् द्वयमपि दृष्ट्वा अस्माभिः अस्माकं बोधं यः अस्ति बोधतले अहं बोधः इति यदस्ति तेन अस्माभिः ज्ञातव्यं मम दैवी सम्पदेव अस्ति इति अवगन्तव्यम्। इत्युक्ते कः अर्थः? दैवी सम्पत् नास्ति चेत् दैवी सम्पत् अस्माभिः सम्पादनीयम् इत्यर्थः। तद् वयं सम्पादयामः चेत् अस्माकं दुःखस्य कारणं नास्ति, वयम् आनन्देन भवितुं शक्नुमः। अर्जुनस्य समीपं किम् उक्तम् इति ज्ञात्वा कथापठनरीत्या पठामः चेत् न पर्याप्तम्। अत्र दैवी सम्पत् किम् इति विवरणं कृतमस्ति, आसुरी सम्पत् किम् इति विवरणं कृतमस्ति। एतद् द्वयमपि ज्ञात्वा अस्माकं अन्तरङ्गे अस्माकम् अहम्बोधेन अस्माकम् अन्तरङ्गे विद्यमान ईश्वरेण अस्माभिः किं चिन्तनीयं? मया दैवी सम्पत् युक्तेन भवितव्यम् इति विचिन्त्य तत्र दैवी सम्पत् इति किं किम् उक्तमस्ति ते गुणाः मयि सन्ति वा इति मया द्रष्टव्यम्। तद् नास्ति चेत् किं च करणीयं? तत् सम्पादनीयम्। आसुरी गुणाः इति तत्र यद् विवरणं कृतमस्ति तत्सर्वं मयि न भवतु इति विचिन्त्य ततः अस्माभिः मुक्तैः भवितव्यम्। आसुरी सम्पत्तः बहिरागन्तव्यम् इति तत्र स्पष्टतया भगवान् उक्तवान् पञ्चमश्लोके। पञ्चमः श्लोकः कः? दैवी सम्पद्विमोक्षाय निबद्धायासुरीमता। दैवी सम्पत् किमर्थं भवति? मोक्षाय भवति। निबद्धायासुरीमता आसुरी सम्पत् किमर्थम् इति मम अभिप्रायः। तद् बन्धनं करोति। संसारलोके पुनः पुनः
जन्म कारणं भवति तद् तस्मात् किं करणीयं मम अभिप्रायः भवान् मम तद् अर्जुनस्य समीपं भवति मा शुच दुःखं न करोतु सम्पदं दैवीमभिजातोऽसि भवान् दैवी सम्पत् सहितमेव जन्म प्राप्तवान् हे पाण्डव इति मम अभिप्रायः तस्य समाधानं करोति भगवान् अस्माकं सर्वेषामपि समाधानं करोति किं समाधानं करोति वयं सर्वे दैवी सम्पत् गुणयुक्ताः एव इति करोति अस्माभिः किं करणीयम् अस्माभिः विचिन्त्य ज्ञातव्यम् अस्माकं बुद्ध्या एव मयि विद्यमानगुणाः मम स्वभावाः मम प्रयत्नः मम प्रवृत्तिः एतत् सर्वम् आसुरी गुणयुक्तमस्ति वा दैवी गुणयुक्तमस्ति वा इति द्रष्टव्यम् नो चेत् दैवी गुण आसुरी गुणयुक्तमेव अस्ति चेत् प्रयत्नेन सर्वं परिवर्तनं कृत्वा दैवी गुणयुक्तैः भवितव्यम् इति तस्य समाधानमस्ति तत्र शाङ्करभाष्ये किं वदति तदपि शीघ्रं पश्यामः दैवी सम्पत् या सा विमोक्षाय संसारबन्धनात् निबद्धाय नियतो बन्धो निबद्धः तदर्थम् आसुरी सम्पत् मता अभिप्रेता यदा राक्षसी च विशेषेण किमपि तत्र दत्तं नास्ति दैवी सम्पत् या दैवी सम्पत् इति यद् वदति तद् पूर्वं यद् विवरणं कृतं तद् विमोक्षाय तत्सर्वं मोक्षाय अस्ति संसारबन्धनात् मोक्षाय इति तत्र स्पष्टं कृतमस्ति संसारबन्धनात् इतः जन्म यद् चक्रमस्ति जननं मरणम् इत्यादि जन्म मरण चक्रतः संसारचक्रतः मोक्षाय एव दैवी सम्पत् भवति अनन्तरम् आसुरी सम्पत् किमर्थम् इति निबद्धाय नियतो बद्धो निबद्धः निबद्धः इत्युक्ते अत्र बन्धनं करोति नियतो बद्धो निबद्धः आसुरी सम्पत् तदर्थमेव अस्ति आसुरी सम्पत् किमर्थमस्ति अत्र बन्धनं करोति तेन बन्धनार्थमेव तत्र तद् भवति तस्मात् सम्पत् मदा आसुरी सम्पत् मदा अभिप्रेता आसुरी सम्पत् बन्धनार्थं भवति अनन्तरं दैवी सम्पत् मोक्षाय भवति विमोक्षाय भवति इति शाङ्करभाष्ये उक्तम् अनन्तरं भवतः किमस्ति इति अत्र पुनः वदति आसुरी सम्पत् मदा अभिप्रेता यदा राक्षसी च राक्षसी इत्यपि तस्य राक्षसी सम्पत् अपि तदर्थमेव इति वदति आसुरी सम्पत् इति वदतु राक्षसी सम्पत् इति वदतु इत्युक्ते तत्र किञ्चित् स्पष्टतानिमित्तं तत्र अस्ति किं वदामः तत्र एक सत्त्वगुण रजोगुण तमोगुण अस्ति सत्त्वगुणं चेत् तत्र किं भवति रजोगुणं चेत् किं भवति तमोगुणं चेत् किं भवति इति तमोगुणयुक्तः चेत् किं भवति इति विवरणं करोति तत्र सत्त्वगुण एव विमुक्तिनिमित्तं भवति रजोगुण तमोगुणादि गुणाः सन्ति चेत् राक्षसी आसुरी स्वभावाः भवन्ति तत्सर्वमपि किमर्थं भवति बन्धनार्थमेव भवति इति तत्र शाङ्करभाष्ये उक्तम् तत्र एवमुक्ते सति अर्जुनस्य अन्तर्गतं भावं किम् अहम् आसुरी सम्पद्युक्तः किं वा दैवी सम्पद्युक्तः एवम् आलोचनारूपम् आलक्ष्य आह भगवान् भाष्ये पुनः वदति एतावत् वदति तदा अर्जुनस्य मनसि संशयः भवति खलु मम आसुरी सम्पत् अस्ति वा राक्षसी सम्पत् अस्ति वा अथवा दैवी सम्पत् अस्ति वा इति तद् व्यक्तं भवतु इति विचिन्त्य भगवान् किं वदति मा शुच शोकं मा आकर्षि सम्पदं दैवीम् अभिजाता इति अभिलक्ष्य जाता इति भावि कल्याण त्वम् असि इत्यर्थः हे पाण्डव भवान् दुःखी न भवतु
भवतः दुःखस्य कारणम् अत्र किमपि नास्ति दैविक प्रकृत्या एव भवान् जन्म प्राप्तवान् इत्येव मम अभिप्रायः भवतः निश्चयेन मङ्गलमेव भवति इति तत्र तस्मिन् श्लोके उक्तं मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव इति भवान् एवम् एव अभिजातः भवान् कथं जन्म प्राप्तवान् भवान् दैवी गुणयुक्तः एव अस्ति इति अवगच्छतु इति उक्त्वा तस्य शाङ्करभाष्यं समापये पञ्चमश्लोकम् एवमस्ति तदुक्त्वा वयम् अद्यतनवर्गं समापयामः दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव अद्यतनवर्गम् अत्र समापयामः सर्वेषां नमस्कारः अग्रिमसप्ताहे वयम् अग्रिमश्लोकान् पठामः दैवी सम्पत् किम् इति उक्तम् आसुरी सम्पत् किम् इति उक्तम् अनन्तरम् अर्जुनस्य समीपं भगवान् उक्तवान् भवान् दैवी सम्पद्युक्तः एव अस्ति तस्मात् भवान् समाधानेन सन्तोषेण भवतु अस्माकं समीपमपि भगवान् अस्माकम् अन्तर्मण्डले वयं चिन्तयामः चेत् तत्र एषः बोधः भवेत् अहम् आसुरी सम्पद् अस्ति आसुरी सम्पद्युक्तः अस्मि इति विचिन्त्य दुःखेन जीवनस्य समापनं न करणीयं दैवी सम्पदेव मयि अस्ति इति विचिन्त्य आसुरी सम्पत् किमपि अस्ति चेत् तत्सर्वं निवारणाय अस्माभिः प्रयत्नः करणीयः इत्यर्थः तस्य तत्र समापयामः सर्वे एकवारं शान्तिमन्त्रमुक्त्वा समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः महोदय धन्यवादः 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 महोदय प्रणमामि धन्यवादाः धन्यवादः महोदय धन्यवादाः महोदय सुप्रभातं सुप्रभातं सर्वेषाम् अमेरिकन् जनानां शुभरात्रि निद्रां कुर्वन्तु धन्यवादः वर्गः धन्यवादः धन्यवादः भगिनी धन्यवादः